अम्मे नारायणा देवी नारायणा लक्ष्मी नारायणा भद्रे नारायणा अम्मे नारायणा देवी नारायणा लक्ष्मी नारायणा भद्रे नारायणा। देवी नारायणीयं दशकं 1 देवी महिमा। यस्मिन्निदं यत इदं यदिदं यदस्मात् उत्तीर्णरूपमभिपश्यति यत्समस्तं नो दृश्यते च वचसां मनसश्च दूरे यद्भाति चादिमहसे प्रणमामि तस्मै। न स्त्री पुमान् न सुरदैत्यनरादयो न क्लीबं न भूतमपि कर्मगुणादयश्च भूमं त्वमेव सदनाद्यविकार्यनन्तं सर्वं त्वया जगदिदं विततं विभाति। रूपं न तेऽपि बहुरूपभृदात्तशक्तिः नाट्यं तनोषि नटवत् खलु विश्वरङ्गे वर्षाणि ते सरसनाट्यकलाविलीना भक्ता अहो सहृदयाः क्षणवन्नयन्ति रूपानुसारि खलु नाम ततो बुधैस्त्वं देवीति देव इति चासि निगद्यमाना। देव्यां त्वयीर्यस उमा कमलाथ वाग्वा देवे तु षण्मुख उमापतिरच्युतो वा। त्वं ब्रह्मशक्तिरपि धातृरमेश रुद्रैः ब्रह्माण्डसर्गपरिपालनसंहृतिश्च राज्ञीव कारयसि शुभ्रुनिजाग्नयैव भक्तेष्वनन्यशरणेषु कृपावती च। माता करोति तनयस्य कृते शुभानि कर्माणि तस्य पतने भृशमेति दुःखं वृद्धौ सुखं च तव कर्म नापि दुःखं त्वं ह्येव कर्मफलदा जगतां विधात्री। सर्वत्र वर्षसि दयामत एव वृष्ट्या सिक्तः सुबीज इव वृद्धिमुपैति भक्तः दुर्बीजवद्व्रजति नाशमभक्त एव त्वं निर्घृणा न विषमा न च लोकमातः। सर्वोपरीश्वरि विभाति सुधा समुद्रः तन्मध्यतः परिवृते विविधैः सुदुर्गैः चत्रायिते त्रिजगतां भवती मणिद्वीपाख्ये शिवे निजपदे हसिताननास्ते। यस्ते पुमानभिदधाति महत्त्वमुच्चैः यो नाम गायति शृणोति च ते विलज्जः यश्चातनोति भृशमात्मनिवेदनं ते सस्वान्यघानि विधुनोति यथा तमोर्कः। त्वान्निर्गुणाञ्च सगुणाञ्च पुमान् विरक्तोः जानाति किञ्चिदपि नो विषयेषु सक्तः ज्ञेया भवत्वमिह मे भवतापहन्त्रीं भक्तिं ददस्व वरदेहि परिपाहि मां त्वम्। नमो देव्यै महादेव्यै शिवायै सततं नमः। नमः प्रकृत्यै भद्रायै नियताः प्रणतां स्मृतां सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यम्बके गौरी नारायणि नमोऽस्तुते नारायणि नमोऽस्तुते।
जय आदिपराशक्ति की जय।